तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। अर्जुन उवाच। अर्जुन उवाच। ज्यायसि चेत् कर्मणस्ते। ज्यायसि चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे माम्। तत्किं कर्मणि घोरे माम्। नियोजयसि केशव। नियोजयसि केशव। ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन। ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे मां नियोजयसि केशव। तत्किं कर्मणि घोरे मां नियोजयसि केशव। ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे मां नियोजयसि केशव। ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन। व्यामिश्रेणेव वाक्येन। बुद्धिं मोहयसीव मे। बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य। तदेकं वद निश्चित्य। येन श्रेयोऽहमाप्नुयाम्। येन श्रेयोऽहमाप्नुयाम्। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच। श्रीभगवानुवाच। लोकेऽस्मिन् द्विविधा निष्ठा। लोकेऽस्मिन् द्विविधा निष्ठा। पुरा प्रोक्ता मया नघ। पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम्। ज्ञानयोगेन साङ्ख्यानाम्। कर्मयोगेन योगिनाम्। कर्मयोगेन योगिनाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम्। ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम्। न कर्मणामनारम्भात्। न कर्मणामनारम्भात्। नैष्कर्म्यं पुरुषोऽश्नुते। नैष्कर्म्यम् पुरुषोऽश्नुते। न च सन्न्यसनादेव। न च सन्न्यसनादेव। सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि। न हि कश्चित् क्षणमपि। जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म। कार्यते ह्यवशः कर्म। सर्वः प्रकृतिजैर्गुणैः। सर्वः प्रकृतिजैर्गुणैः। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य। कर्मेन्द्रियाणि संयम्य। य आस्ते मनसा स्मरन्। यः आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा। इन्द्रियार्थान् विमूढात्मा। मिथ्याचारः स उच्यते। मिथ्याचारः स उच्यते। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा। यस्त्विन्द्रियाणि मनसा। नियम्यारभतेऽर्जुन। नियम्यारभतेऽर्जुन। कर्मेन्द्रियैः कर्मयोगम्। कर्मेन्द्रियैः कर्मयोगम्। असक्तः स विशिष्यते। असक्तः स विशिष्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन। कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते। कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन। कर्मेन्द्रियै कर्मयोगमसक्तः स विशिष्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वम्। नियतं कुरु कर्म त्वम्। कर्म ध्यायो ह्यकर्मणः। कर्म ध्यायो ह्यकर्मणः। शरीरयात्रापि च ते। शरीरयात्रापि च ते। न प्रसिद्ध्येद कर्मणः। न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ध्यायो ह्यकर्मणः। नियतं कुरु कर्म त्वं कर्म ध्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ध्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ध्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्था कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। मुक्तसङ्गः समाचर। मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञार्था कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञार्थं कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञाः प्रजा सृष्ट्वा। सह यज्ञाः प्रजा सृष्ट्वा। पुरोवाच प्रजापतिः। पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वम्। अनेन प्रसविष्यध्वम्। एष वोऽस्त्विष्टकामधुक्। एष वोऽस्त्विष्टकामधुक्। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वमेष वोऽस्त्विष्टकामधुक्। अनेन प्रसविष्यध्वमेष वोऽस्त्विष्टकामधुक्। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वमेष वोऽस्त्विष्टकामधुक्। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वमेष वोऽस्त्विष्टकामधुक्। देवान् भावयतानेन। देवान् भावयतानेन। ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। परस्परं भावयन्तः। परस्परं भावयन्तः। श्रेयः परमवाप्स्यथ। श्रेयः परमवाप्स्यथ। देवान् भावयतानेन ते देवा भावयन्तु वः। देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा। इष्टान् भोगान् हि वो देवा। दास्यन्ते यज्ञभाविताः। दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो। तैर्दत्तानप्रदायैभ्यो। यो भुङ्क्ते तेन एव सः। यो भुङ्क्ते तेन एव सः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्ते तेन एव सः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्ते तेन एव सः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्ते तेन एव सः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्ते तेन एव सः। यज्ञशिष्टाशिनः सन्तो। यज्ञशिष्टाशिनः सन्तो। मुच्यन्ते सर्वकिल्बिषैः। मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा। भुञ्जते ते त्वघं पापा। ये पचन्त्यात्मकारणात्। ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नाद्भवन्ति भूतानि। अन्नाद्भवन्ति भूतानि। पर्जन्यादन्नसम्भवः। पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यो। यज्ञाद्भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि। कर्म ब्रह्मोद्भवं विद्धि। ब्रह्माक्षरसमुद्भवम्। ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म। तस्मात् सर्वगतं ब्रह्म। नित्यं यज्ञे प्रतिष्ठितम्। नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम्। नानुवर्तयतीह यः। नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो। अघायुरिन्द्रिया रामो। मोघं पार्थ स जीवति। मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्यात्। यस्त्वात्मरतिरेव स्यात्। आत्मतृप्तश्च मानवः। आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टः। आत्मन्येव च सन्तुष्टः। तस्य कार्यं न विद्यते। तस्य कार्यं न विद्यते। यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः। यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततम् कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि कर्मणैव हि संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि कर्मणैव हि संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि कर्मणैव हि संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तद्देवेतरो जनः स यत् प्रमाणं कुरुते। स यत् प्रमाणं कुरुते। लोकस्तदनुवर्तते। लोकस्तदनुवर्तते। यद्यदाचरति श्रेष्ठस्तत्तद्देवेतरो जनः। यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः। स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। यद्यदाचरति श्रेष्ठस्तत्तद्देवेतरो जनः। स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः। स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किञ्चन। त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यम्। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयम्। यदि ह्यहं न वर्तेयम्। जातु कर्मण्यतन्द्रितः। जातु कर्मण्यतन्द्रितः। मम वर्त्मानुवर्तन्ते। मम वर्त्मानुवर्तन्ते। मनुष्याः पार्थ सर्वशः। मनुष्याः पार्थ सर्वशः। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उत्सीदेयुरिमे लोका। उत्सीदेयुरिमे लोका। न कुर्यां कर्म चेदहम्। न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्याम्। शङ्करस्य च कर्ता स्याम्। उपहन्यामिमाः प्रजाः। उपहन्यामिमाः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्ता स्यामुपहन्यामिमाः प्रजाः। शङ्करस्य च कर्ता स्यामुपहन्यामिमाः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्। शङ्करस्य च कर्तास्यामुपहन्यामि माः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शङ्करस्य च कर्तास्यामुपहन्यामि मा प्रजाः। सक्ताः कर्मण्यविद्वांसो सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत। कुर्याद्विद्वांस्तथा सक्तः कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् चिकीर्षुर्लोकसङ्ग्रहम्। सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत। कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम् कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम्। सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम्। सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् अज्ञानां कर्मसङ्गिनाम्। जोषयेत् सर्वकर्माणि जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन्। न बुद्धिभेदं जनयेदज्ञानां कर्मसङ्गिनाम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम्। जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। न बुद्धिभेदं जनयेदज्ञानां कर्मसङ्गिनाम् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियमाणानि प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः। अहङ्कारविमूढात्मा अहङ्कारविमूढात्मा कर्ताहमिति मन्यते कर्ताहमिति मन्यते। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः। अहङ्कारविमूढात्मा कर्ताहमिति मन्यते अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। गुणकर्म विभागयोः। गुणकर्म विभागयोः। गुणा गुणेषु वर्तन्त। गुणा गुणेषु वर्तन्त। इति मत्वा न सज्जते। इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढाः। प्रकृतेर्गुणसम्मूढाः। सज्जन्ते गुणकर्मसु। सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान्। तान् कृत्स्नविदो मन्दान्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। मयि सर्वाणि कर्माणि। मयि सर्वाणि कर्माणि। सन्न्यस्याध्यात्मचेतसा। सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा। निराशीर्निर्ममो भूत्वा। युध्यस्व विगतज्वरः। युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यम्। ये मे मतमिदं नित्यम्। अनुतिष्ठन्ति मानवाः। अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तो। श्रद्धावन्तो न सूयन्तो। मुच्यन्ते तेऽपि कर्मभिः। मुच्यन्ते तेऽपि कर्मभिः। ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदभ्यसूयन्तो ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढांस्थान् सर्वज्ञानविमूढांस्थान् विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः। सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति निग्रहः किं करिष्यति। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तौ ह्यस्य परिपन्थिनौ। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत्। छेत्तौ ह्यस्य परिपन्थिनौ। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत्तौ ह्यस्य परिपन्थिनौ। श्रेयान् स्वधर्मो विगुणः। श्रेयान् स्वधर्मो विगुणः। परधर्मात् स्वनुष्ठितात्। परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः। स्वधर्मे निधनं श्रेयः। परधर्मो भयावहः। परधर्मो भयावहः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच। अर्जुन उवाच। अथ केन प्रयुक्तोऽयम्। अथ केन प्रयुक्तोऽयम्। पापं चरति पूरुषः। पापं चरति पूरुषः। अनिच्छन्नपि वार्ष्णेय। अनिच्छन्नपि वार्ष्णेय। बलादिव नियोजितः। बलादिव नियोजितः। अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः। अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच। श्रीभगवानुवाच। काम एष क्रोध एषः। काम एष क्रोध एषः। रजोगुणसमुद्भवः। रजोगुणसमुद्भवः। महाशनो महापाप्मा। महाशनो महापाप्मा। विध्येनमिह वैरिणम्। विध्येनमिह वैरिणम्। काम एष क्रोध एष रजोगुणसमुद्भवः। काम एष क्रोध एष रजोगुणसमुद्भवः। महाशनो महापाप्मा विध्येनमिह वैरिणम्। महाशनो महापाप्मा विध्येनमिह वैरिणम्। काम एष क्रोध एष रजोगुणसमुद्भवः। महाशनो महापाप्मा विध्येनमिह वैरिणम्। काम एष क्रोध एष रजोगुणसमुद्भवः। मनोशनो महापाप्मा विध्येनमिह वैरिणम्। धूमेनाव्रियते वह्निः। धूमेनाव्रियते वह्निः। यथादर्शो मलेन च। यथादर्शो मलेन च। यथोल्बेनावृतो गर्भः। यथोल्बेनावृतो गर्भः। तथा तेनेदमावृतम्। तथा तेनेदमावृतम्। धूमेनाव्रियते वह्निर्यथादर्शो मलेन च। धूमेनाव्रियते वह्निर्यथादर्शो मलेन च। यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। धूमेनाव्रियते वह्निर्यथादर्शो मलेन च। यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। धूमेनाव्रियते वह्निर्यथादर्शो मलेन च। यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन। आवृतं ज्ञानमेतेन। ज्ञानिनो नित्यवैरिणा। ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय। कामरूपेण कौन्तेय। दुष्पूरेणानलेन च। दुष्पूरेणानलेन च। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय दुष्पूरेणानलेन च। कामरूपेण कौन्तेय दुष्पूरेणानलेन च। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय दुष्पूरेणानलेन च। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय दुष्पूरेणानलेन च। इन्द्रियाणि मनो बुद्धिः। इन्द्रियाणि मनो बुद्धिः। अस्याधिष्ठानमुच्यते। अस्याधिष्ठानमुच्यते। एतैर्विमोहयत्येष। एतैर्विमोहयत्येष। ज्ञानमावृत्य देहिनम्। ज्ञानमावृत्य देहिनम्। इन्द्रियाणि मनो बुद्धिरस्याधिष्ठानमुच्यते। इन्द्रियाणि मनो बुद्धिरस्याधिष्ठानमुच्यते। एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। इन्द्रियाणि मनो बुद्धिरस्याधिष्ठानमुच्यते। एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। इन्द्रियाणि मनो बुद्धिरस्याधिष्ठानमुच्यते। एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। तस्मात् त्वमिन्द्रियाण्यादौ। तस्मात् त्वमिन्द्रियाण्यादौ। नियम्य भरतर्षभ। नियम्य भरतर्षभ। पाप्मानं प्रजहिह्येनम्। पामानं प्रजहिष्येनम् ज्ञानविज्ञाननाशनम् ज्ञानविज्ञाननाशनम्। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ। पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ। पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ। पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्याहुः। इन्द्रियाणि पराण्याहुः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। यो बुद्धेः परतस्तु सः। यो बुद्धेः परतस्तु सः। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः। मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः। एवं बुद्धेः परं बुद्ध्वा। एवं बुद्धेः परं बुद्ध्वा। संस्तभ्यात्मानमात्मना। संस्तभ्यात्मानमात्मना। जहि शत्रुं महाबाहो। जहि शत्रुं महाबाहो। कामरूपं दुरासदम्। कामरूपं दुरासदम्। एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना। एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना। जहि शत्रुं महाबाहो कामरूपं दुरासदम्। जहि शत्रुं महाबाहो कामरूपं दुरासदम्। एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना। जहि शत्रुं महाबाहो कामरूपं दुरासदम्। एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना। जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। कर्मयोगो नाम तृतीयोऽध्यायः।